प्रथम अध्यायम् अर्जुनविषादयोगम् ॐ श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच मोदट श्लोकम् धर्मक्षेत्रे कुरुक्षेत्रे युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच रेडवश्लोकमु दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजावचनमब्रवीत् मूढवश्लोकं पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता नालगवश्लोकम् अत्र शूरामहेश्वासाः भीमार्जुनसमायुधी युयुधानो विराटश्च द्रुपदश्च महारथः ऐदवश्लोकं दृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः